अग्ने अत्रिवन्मनसा गृणानो अस्माकं वाजविराधम्यसदस्य स्वाता अग्ने तन्वं विप्रयासासौ भगवायुजसा स्वावेलष्टमेदोयदिष्टं तवेन्द्रं विष्णोरनुदन्तरेम नागेशमुच्चमविसम्मदानो वैष्णवीं लोकयमाद्यन्ता कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्रीमन्मा नवदुर्गदेवताय नमोऽस्तुते नमो नमः पाद्यं समर्पयामि मुखे सुताजलिं समर्पयामि श्रीमन्मा नवदुर्गदेवताय नमोऽस्तुते नमो नमः ज्ञानगुरुवे नानाकृते सुसिता आग्रे सर्वदेवानां ध्रुवो इन्द्रियः दशाङ्गमुग्रहपेदं दुरन्दं दुर्वारं रूपं दास्यामि देवेशा गृहान्दयामया साध्यं दिवक्ति दुर्मिक्तं महेन्या योगितप्रिया गृहान् मङ्गलादेवं त्रैलोक्यं दिव्यापः भक्त्याय प्रयच्छामि देवाय परमात्मने त्रायमान् नरकात् घोरा दिव्यदेवते नमो श्री श्रीमन्महापरब्रह्मस्वरूपदेवताय नमो श्री नमो नमः धूपमाग्नापयामि साक्षात् देवं दर्शयामि धूपदीपानन्ददुता आगमयं समर्पयामि मंगलम गोदरेन्द्राय महानीय गणात्मने चक्रवर्ती गणोदयाय सार्वभौमाय मंगलम श्रीमन्महानिष्ठान देवता అలాగే అక్షంతల పువ్వులు తీసుకొని ఆ యొక్క అమ్మవారికి మనస్ఫూర్తిగా ధ్యానం చేసుకొని ఈరోజు లలితా త్రిపుర సుందరి అవతారం ఆ యొక్క అమ్మవారికి మనస్ఫూర్తిగా ధ్యానం చేసుకొని श्रीमन्महादेवी देवताय नमो श्री नमो नमः श्रीमाता श्री महाराज्ञे श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकाया समुद्यता उद्यद्भानुसहस्राभा त्रिदुर्बाहो समन्विता रामेश्वरोपभाषाख्या क्रोधाकारान् मुखोद्वला मनोरूपेक्षु मोदण्डा पञ्चधर्मा तथा रजक्षया यजन्मदा आपो जनैराजना श्रीमन्महानिष्ठान देवताय नमोऽस्तुते नमो नमः शुद्धस्नानं समर्पयामि पंचामृताभिषेकं समर्पयामि दर्शनं తీసుకోండి ओम अभे वस्रा सुवदना नवया विरेण सुरोगा पूयमाना अभि चंद्रा भर्तवे नयन्य विश्वा आदन आदेव सोमः श्रीमन्महानिष्ठान देवी देवी श्रोमणमस्तु श्रीमन्महाललिता त्रिपुर सुंदरी देवी देवताय नमो नमः श्रेयं समर्पयामि कुङ्कुमा वरे वन्दारयामि हरिद्रा लोकप्रियाय नमः वाग्नाय नमः सर्वविद्याय नमः पार्वतीये नमः जीवमूर्ताय नमः वन्दिताय नमः विवर्धिताय नमः ज्योत्यै नमः मंत्रिणे नमः योगिने नमः योगनिष्ठाय नमः योगिचेताय नमः कष्टाय नमः ज्ञानरूपाय नमः निराकाराय नमः भक्तविष्टाय नमः भवाय नमः धूपदीपार्घ्यं समर्पयामि सावित्रीवम्म गायत्रीवम्म शर्वाणि गीर्वाणि सावित्रीवम्म गायत्रीवम्म सर्वेन्दु मुखमा तल्ली सिरुलिव्वम्म करुणितवम्म अमृतं ब्रह्मा भूर्भुवस्वर ईशानः सर्वविद्यानां पदे पापोऽहं पापकर्माणां पापात् मम पापं भव त्रायमा कृपया देव शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव शरणमेव सदात्मानं बोधि यदमनन्तं बोधि शरणमैश्वर्यं भवति शतमिति शतम्
भूमिभारका एते श्यामविरोधेन ब्रह्मगर्भसमारभे शाकिने ढाकिने ग्रहबन्धन आवेशय पुष्पर सत्यगादेकादेव गर्भगबन्धन सर्पमुखबन्धनं नारे मुखबन्धन सभा मुखबन्धन चन्द्रमुखबन्धनं तं तं पट् श्रीमन्महादेवी देवतायै नमोऽस्तुते नमो नमः ये भूताः प्रतरन्ति देवारक्तं हरिमिच्छन्ति विदरस्य प्रेस्य हरिं पुष्टिं कामो हरामि मयं पुष्टिं पुष्टिर्वदर्तु धातु श्रीमन्महारिष्टान् देवतायै नमोऽस्तुते नमो नमः हरिष्टान् परब्रह्मधरो देवतायै नमो नमः ये भूताः प्रतरन्ति देवारक्तं हरिं पुष्टिं कामो हरामि मयं पुष्टिं पुष्टिर्वदर्तु धातु ఇంటనుకున్నాయి అంత వైల్డ్ కార్డు ఉండదు వెనుక అంతే కానీ తిన్న గంజులు అన్నీ ఎక్కడెక్కడనే ఉంటాయి. అంటే ఇప్పుడు మీరు నైట్ ఏం తిన్నారా?